श्रीसुदर्शनाष्टकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिल दुष्कर्मकर्शन निगमसद्धर्मदर्शन जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिल दुष्कर्मकर्शन निगमसद्धर्मदर्शन जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। शुभजगद्रूपमण्डन सुरगणत्रासखण्डन शतमख ब्रह्मवन्दित शतपथ ब्रह्मनन्दित प्रथित विद्वत्सपक्षित भज दहिर्बुध्न्यलक्षित जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। स्फुटतटिज्जालपिञ्जर पृथुतरज्वालपञ्जर परिगतप्रत्नविग्रह पटुतरप्रज्ञदुर्ग्रह प्रहरणग्राममण्डित परिजनत्राणपण्डित जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। निजपदप्रीतसद्गण निरुपधिस्फीतषड्गुण निगमनिर्व्यूढवैभव निजपरव्यूहवैभव हरिहयद्वेषिदारण हरपुरप्लोषकारण जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। तनुजविस्तारकर्तन जनितमिश्राविकर्तन दनुजविद्यानिकर्तन भजद विद्यानिवर्तन अमरदृष्टस्वविक्रम समरजुष्टभ्रमिक्रम जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। प्रतिमुखालीढबन्धुर पृथुमहाहेति दन्तुर विकटमाया बहिष्कृत विविधमाला परिष्कृत स्थिरमहायन्त्रतन्त्रित दृढदया तन्त्रयन्त्रित जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। महितसम्पत्सदक्षर विहितसम्पत्षडक्षर षडरचक्रप्रतिष्ठित सकलतत्त्वप्रतिष्ठित विविधसङ्कल्पकल्पक विबुधसङ्कल्पकल्पक जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। भुवननेत्रत्रयीमय सवनतेजस्त्रयीमय निरवधिस्वादुचिन्मय निखिलशक्ते जगन्मय अमितविश्वक्रियामय शमितविश्वग्भयामय जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। भुवननेत्रत्रयीमय सवनतेजस्त्रयीमय निरवधिस्वादुचिन्मय निखिलशक्ते जगन्मय अमितविश्वक्रियामय शमितविश्वग्भयामय जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। द्विचतुष्कमिदम् प्रभूतसारम् पठताम् वेङ्कटनायकप्रणीतम् विषमेऽपि मनोरथः प्रधावन् न विहन्येत रथाङ्गधुर्यगुप्तः। द्विचतुष्कमिदम् प्रभूतसारम् पठताम् वेङ्कटनायकप्रणीतम्
विषमेऽपि मनोरथः प्रधावन् न विहन्येत रथाङ्गधुर्यगुप्तः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनश्चक्रराजः तेजोव्यूहो महाद्युतिः सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान् अनेकादित्यसङ्काशः प्रोद्यज्ज्वालाभिरञ्जितः सौदामिनी सहस्राभो मणिकुण्डलशोभितः पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः हरान्तः करणोद्भूत रोषभीषणविग्रहः हरिपाणिलसत्पद्म विहारारमनोहरः श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः चतुर्दशसहस्रारः चतुर्वेदमयो नलः भक्तचान्द्रमसज्ज्योतिः भवरोगविनाशनः रेफात्मको मकारश्च रक्षोऽसृग्रूषिताङ्गकः सर्वदैत्यग्रीवनाळ विभेदनमहागजः भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः रक्तमाल्याम्बरधरो रक्तचन्दनरोषितः रजोगुणाकृतिः शूरो रक्षः कुलयमोपमः नित्यक्षेमकरः प्राज्ञो पाषण्डजनखण्डनः नारायणाज्ञानुवर्ती नैगमान्तप्रकाशकः बलिनन्दनदोर्दण्ड खण्डनो विजयाकृतिः मित्रभावी सर्वमयो तमो विध्वंसकस्तथा रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत् हरिमाया गुणोपेतो अव्ययोऽक्षस्वरूपभाक् परमात्मा परम् ज्योतिः पञ्चकृत्यपरायणः ज्ञानशक्तिबलैश्वर्य वीर्यतेजः प्रभामयः सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः जीवो गुरुर्हंसरूपो पञ्चाशत्पीठरूपकः मातृकामण्डलाध्यक्षो मधुध्वंसी मनोमयः बुद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः स्रष्टाक्रियास्पदः शुद्धो आधारश्चक्ररूपकः निरायुधो ह्यसंरम्भः सर्वायुधः समन्वितः ओङ्काररूपी पूर्णात्मा आङ्कारः साध्यबन्धनः ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः क्लीङ्कारमोहनाकारो हूम्फटक्षोभणाकृतिः
इन्द्रार्चितमनोवेगो धरणीभारनाशकः वीराराध्यो विश्वरूपः वैष्णवो विष्णुरूपकः सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः। श्री भृगु संहितोक्त श्री सुदर्शन कवचम्। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनम् तु कवचम् पवित्रम् ब्रूहि तत्त्वतः। नारद उवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रम् परमाद्भुतम् सौदर्शनम् तु कवचम् दृष्टादृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् तथा स्मृतम् सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते। ह्राम् बीजम् शक्तिरत्रोक्ता श्रीम् क्रोम् कीलकमिष्यते। शिरः सुदर्शनः पातु ललाटम् चक्रनायकः। घ्राणम् पातु महादैत्यरिपुरव्याद्दृशौ मम। सहस्रारश्रुतिम् पातु कपोलम् देववल्लभः। विश्वात्मा पातु मे वक्त्रम् जिह्वाम् विद्यामयो हरिः। कण्ठम् पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः। भुजौ मे पातु विजयी करौ कैटभनाशनः। षट्कोणः संस्थितः पातु हृदयम् धाम मामकम्। मध्यम् पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम्। सर्वायुधमयः पातु कटिम् श्रोणिम् महाद्युतिः। सोमसूर्याग्निनयनः ऊरू पातु च मामकौ। गुह्यम् पातु महामायो जानुनीतु जगत्पतिः। जङ्घे पातु ममाजस्रम् अहिर्भुज्ञः सुपूजितः। गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः। सकलायुधसम्पूर्णो निखिलाङ्गम् सुदर्शनः। य इदम् कवचम् दिव्यम् परमानन्ददायिनम्। सौदर्शनमिदम् यो वै सदा शुद्धः पठेन्नरः तस्यार्थसिद्धिर्विपुला करस्था भवति ध्रुवम्। कूष्माण्डचण्डभूताद्याः ये च दुष्टा ग्रहाः स्मृताः पलायन्ते निशम्भीताः वर्मणोऽस्य प्रभावतः। कुष्ठापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्त्ये तन्मन्त्रिताम्बूपानात् 7 दिनावधि। अनेन मन्त्रिताम् मृत्स्नाम् तुलसीमूलसंस्थिताम् ललाटे तिलकम् कृत्वा मोहयेत् त्रिजगन्नरः। वर्मणोऽस्य प्रभावेन सर्वान् कामान् अवाप्नुयात्। श्री सुदर्शन षट्कम्। सहस्रादित्यसङ्काशम् सहस्रवदनम् प्रभुम् सहस्रदम् सहस्रारम् प्रपद्येऽहम् सुदर्शनम्। हसन्तम् हारकेयूरमुकुटाङ्गदभूषणम् भूषणैर्भूषिततनुम् प्रपद्येऽहम् सुदर्शनम्। स्राकारसहितम् मन्त्रम् पठन्तम् शत्रुनिग्रहम् सर्वरोगप्रशमनम् प्रपद्येऽहम् सुदर्शनम्। रणत्किङ्किणिजालेन राक्षसघ्नम् महाद्भुतम् व्याप्तकेशम् विरूपाक्षम् प्रपद्येऽहम् सुदर्शनम्। हुङ्कारभैरवम् भीमम् प्रणतार्तिहरम् प्रभुम् सर्वपापप्रशमनम् प्रपद्येऽहम् सुदर्शनम्।
फट्कारान्तमनिर्देश्यम् महामन्त्रेण संयुतम् शुभम् प्रसन्नवदनम् प्रपद्येऽहम् सुदर्शनम् एतैः षड्भिस्तुतो देवो भगवान् श्रीसुदर्शनः रक्षाम् करोति सर्वात्मा सर्वत्र विजयी भवेत्।